गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः श्री स्वामी श्री गणेशाय नमः श्री श्रीसरस्वते नमः श्री गुरुभ्यो नमः श्रीकुलदेवताय नमः श्री अक्कल कोट निवासी पूर्ण दत्तावतार यतिवर्य स्वामी राजाय नमः ब्रह्मानन्दपरमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतगगनसदृशं तत्त्वमत्स्यदिलक्षम् एकं नित्यं विमलमचलं सर्वधिसाक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं, तं नमामि ॐ रक्ताङ्गरक्तवर्णपद्मनेत्रसुहास्यवदनम् कन्थाटोपी च मालादण्डकमण्डलोधर कट्याङ्कर रक्षक त्रैगुण्यरहित त्रैलोक्यपालक विश्वनायक भक्तवत्सल कलियुगे श्रीस्वामिसमर्थावतार्धारक पाहि माम् पाहि माम् पाहिमा